पशूनां पतिं पापनाशं परेशं गजेन्द्रस्य कृतिं वसानं वरेण्यं जटाजूटमध्ये स्फुरदात्कवारिं महादेवमेकं स्मरामि स्मरामि महेशं सुरेशं सुरारार्तिनाशं विभुं विश्वनाथं विभूत्याङ्गभूषम् निरूपाक्षमिर्दवहित्रीनेत्रं सदानन्दमीडे प्रभुं पञ्चवक्त्रम् गिरीशं गणेशं गले नीलवर्णं गवेन्द्रादिरुद्रं गुणातीतरूपम् भवं भास्करं भस्मनाभूषिताङ्गं भवानीकल्त्रं भजे पञ्चवक्त्रम् शिवाकान्तशम्भु शशाङ्कार्धमौले महेशानशूलिना जटाजूट आद्रना त्वमेको जगद्व्यापको विश्वरूपं प्रसीद प्रसीद प्रभो पूर्णरूप परात्मानमेकं जगदीशमाद्यं निरीहं निराकारमोङ्कारवेद्यम् यतो जायते पालयते येन विश्वं तमीशं भजे लीयते यत्र विश्वम् न भूमिर्न चापो न बहिर्न वायु न चाकशमास्ते न तन्द्रा न निद्रा न ग्रीष्मो न शीतं न देशो न वेशो न यस्यादि अस्ति मूत्रे स्त्रमूर्तितमीडे अजं शाश्वतं कारणं कारणानां शिवं केवलं भास्कं भास्यकानाम् तुरीयं तमापारमाद्यान्तहीनं प्रपद्ये परं पावनं द्वैतहीनम् नमस्ते नमस्ते विभो विश्वमूर्ते नमस्ते नमस्ते चिदानन्दमूर्ते नमस्ते नमस्ते तपोयोग्यगम्य नमस्ते नमस्ते श्रुतिज्ञानगम्य प्रभो शूलपाणे विभो विश्वनाथ महादेव शम्भो महेश्त्रीयनेत्र शिवाकान्त शान्त स्मरारे पुरारे त्वदन्यो वरेण्यो न मान्यो न गण्या शम्भो महेश करुणामय शूलपाणे गौरीपते पशुपते पशुपाशिनाशना काशीपते करुण्या जगत देत देख स्तंभ सिंहापासि विद्वासि महेश्वरसि त्वतो जगद्वती देव भव्य स्मरारे त्वयेव तिष्ठति जगमन्न विश्वनाथ त्वयैव गच्छति लयं जगदेशति
लिंगात्मकं हर चराचर विश्वरूपनी। हर हर महादेव वेद सार शिव स्तुति समाप्ति। आदि शंकराचार्य पशूनां पति पापनाशं परेशम्।